सौतिः उवाच एवमाभाष्यतं ब्रह्मा जगाम स्वं निवेशनम् ततः सस्मार्हेरम्बं व्यास सत्यवतीसुतः स्मृतमात्रो गणेशानो भक्तचिन्तितपूरकः तत्राजगाम विघ्नेशो वेदव्यासो यतः स्थितः पूजितश्चोपवष्टश्च व्यासेनोक्तसत्तादनघः लेखको भारतस्यास्य भवत्वं गणनायक मयैव प्रोच्यमानस्य मनसा कल्पितस्य च श्रुत्वैतत् प्राह विघ्नेशो यदि मे लेखनीषणं लिखितो नावतिष्ठेत तदा स्यां लिखितो लेखको ह्यहम् व्यासोऽप्युवाच तं देवं बुद्ध्वा मा लिख क्वचित् ओमित्युक्त्वा गणेशोऽपि बभूव किल लेखकः ग्रन्थें तथा चक्रे मुनिर्गूढं कुतूहलात् यस्मिन् प्रतिज्ञया प्राह मुनिर्द्वैपायनस्त्विदम् अष्टोश्लोकसहस्राणि अष्टोश्लोकशतानि च अहं वेद्मि शुको वेत्ति सञ्जयो वेत्ति वा न वा तत्श्लोककूटमद्यापि ग्रथीतं सुदृढं मुने भेक्तुं न शक्यतेऽर्थस्य गुणत्वात् प्रसृतस्य च सर्वज्ञोऽपि गणेशो यत्क्षणमास्ते विचारयन् तावच्चकार व्यासोऽपि श्लोकानन्यान् बहूनपि अज्ञानतिमिरान्धस्य लोकस्य तु विचेष्टतः ज्ञानाञ्जनशलाकाभिर्नेत्रोन्मीलनकारकं धर्मार्थकाममोक्षार्थे समासव्यासकीर्तनेः तथा भारतसूर्येण नृणाम विनिहतं तमः पुराणपूर्णचन्द्रेण श्रुतिज्योत्स्नाः प्रकाशिताः नृबुद्धिकैरवाणां च कृतमेतत् प्रकाशनम् इतिहासप्रदीपेन मोहावरणाधातिना लोकगर्भाग्रहं कृत्स्नं यथावत् सम्प्रकाशितं संग्रहध्याय बीजो वे पौलोमस्तिकमूलवान् सम्भवस्कन्धविस्तारः सभारण्यविटङ्कवान् अरणिपर्व रूपाढ्यो विराटोद्योग सारवान् भीष्मपर्व महाशाखो द्रोणपर्व पलाशवान् कर्णपर्व सितेः पुष्पैः शल्यपर्व सुगन्धिभिः स्त्रीपर्वेश कविश्रामः शान्तिपर्व महाफलः अश्वमेधामृतस्त्वाश्रमस्थानः संश्रयः मौसलाश्रुतिसङ्क्षेपः शिष्टद्विजनिषेवितः सर्वेषां कविमुख्यानामुपजीप्यो भविष्यति पर्जन्य एव भूतानाम् अक्षयो भारतद्रुमः।